आर्याशतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता। कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणसृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे। चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुधाधारा। कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वत सार्वभौम सर्वस्वं। पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं। परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया। ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरमैदं पर्यं चकास्ति निगमानां। श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकित भुवनभूमानम्। आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे। तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम्। काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां। कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषां चिद्भवतु चिद्विलासानाम्। आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरमवलम्बे। अधिकाञ्चिपरमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन। अङ्कितशङ्करदेहाम् अङ्कुरितोरोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीमद्राक्षं काञ्चिदद्भुतां बालां। मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा। मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चिमनो मे मनसिज साम्राज्यगर्वबीजेन। धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीम् इन्दुमयीमम्बाम् अनुकम्पमादिमामीक्षे। लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्थरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचसीम्नि शाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्ध्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीम्नि कम्पायाः तरुणिम सर्वस्वमाद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पशरं सविधसीम्नि कम्पायाः अद्राक्षमात्तयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलेः संश्रितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीमुपास्महे शम्भोः येन शिशुदीर्घलोचनं येन परिपन्थि सन्ततं नमतां एकाम्रनाथजीवितमेवं पददूरमेकमवलम्बे स्मयमानमुखं काञ्चीमयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषि काञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते जनो मनोऽयं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षेमहि काञ्चीपुरे विपुल स्तनकलशकरिमपरशिवतं विद्रुमसहचरदेहं विभ्रम समवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चीदेशसौहार्दं कुङ्कुमशोणैर्निशितं कुशलपथं शम्भुसुकृतसम्भारैः अङ्कितकचेन केनचित् अन्धरङ्कनौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् उररीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महि कोमलम् आगमसंलापसारयाथार्थ्यं पुञ्चितकरुणमुदञ्चित। सिञ्चितमणिकाञ्छि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम्। लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैः ममास्तु सारूप्यं वदनारविन्दवक्षोः वामाङ्गतटीवशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षी। बाधाकरीं भवाब्धेः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः। कलयाम्यन्तः शशधर कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठिनिलयां वलयाङ्कसुन्दरीमम्बाम् शर्वादिपरमसाधक गुरुवाणीताय कामपीठजुषे सर्वाकृतयेशो निमगर्वाय अस्मै समर्प्यते हृदयम्। समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया नमया लभ्येत किं नु तादात्म्यम्। जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोः अम्भः सुबम्भ्रमीति शिला कुण्डलिकुमारिकुटिले चण्डिचराचरसवित्रिचामुण्डे गुणिनी गुहारणी गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी। अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वं शिव शिव पश्यन्ति समम्। श्रीकामाक्षिकटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवति बिम्बोष्ठं कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुघा भव कमले कामकले कामकोटि कामाक्षि मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरचक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षीम्।